देवी प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरी पाहि विश्वम् त्वमीश्वरी देवि चराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतः स्थितासि अपाङ्स्वरूपस्थितया त्ववैतदप्यायते कृत्स्नमलङ्ख्यवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्यमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः। विद्याः समस्तास्तवो देवि भेदा स्त्रियः समस्ता सकला जगत्सु त्ववैकया पूरितमन्नैवैतत् आदि स्तुतिः स्तव्यपरापरुक्तिः सर्वभूता यदा देवी सर्गभुक्ति।